हार्दं स्वागतम्। कक्षां प्रारभामहे। येनाक्षरतमां नाजमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। येन धौता गिरः पुंसां विमलैः शब्दवारिभिः तमश्चाज्ञानजं भिन्नं तस्मै पाणिनये नमः। अज्ञानान्धस्य लोकस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। So we will first do the revision of the Dvitiya Pada, Saptamadhyaya Dvitiya Pada. Those who have memorized the entire Pada, kindly raise your hand. First we will start with those who have memorized. Those who have memorized the entire Pada, kindly raise your hand. Arun Kumar Mahodaya, I think your message you have memorized. No, I memorized up to 80 only. 80, okay. Okay, I thought I saw your message memorized and chanted, so I thought No, 7.2.1 to 7.2.80 I have put. 80, okay. Yeah. Okay, wait, I will come to you. Anyone else who has chanted the entire Pada? Sorry, memorized the entire Pada? No one, okay. Those who have memorized till 80, can you raise your hand? 80 or even 100, if anyone of you have memorized. Okay. We'll start with Arun Kumar Mahodaya. Start chanting from the first sutra. अथ पाणिनीयसूत्रपाठे सप्तमाध्याये द्वितीयः पादः शुचिवृद्धिः परस्मैपदेषु अतोऽल्रान्तस्य वदव्रजहलन्तस्याचः नेति ह्म्यन्तक्षणस्वसजागृनिष्वेदितां पूर्णोतेर्विभाषा अतो हलादेर्लघोः. 1 second महोदय. पूर्णोतेर्विभाषा अतो हलादेर्लघोः नेड्वशिकृति तीतूत्रथसीसरकसेषु च एका च उपदेशेऽनुदात्तात् श्रीयुकः इति सनिग्रहगुहोश्च कृसृभृवृस्तु ध्रुसुश्रुवो लिटि सुश्रुवो लिटि स्वीदितो निष्ठायां यस्य विभाषा आदितश्च विभाषा भावादिकर्मणोः शुद्ध स्वातध्वान्त लग्नम्लिष्ट विरिब्ध फाण्ट बाढानि मंथ मनस्तपस् सक्ता विस्पष्ट स्वरानायास वृषेषु. There मंथ मनस तमस सक्ता. मंथ मनस तमस सक्ता विस्पष्ट स्वरानायास वृषेषु दृशिससी वैयात्ये दृढ़ स्थूल बलयोः प्रभौ परिवृडः. Will I continue, Mahodaya? We'll stop there. Okay. Devavrata. Yes, Mahodaya. प्रभो परिवृढः कृच्छ्रगहनयोः कषः कुशिरविशब्दने अर्धे सन्निविभ्यः अभेश्च विदूर्ये नेरध्ययने वृत्तं पादान्तशान्तपूर्णदस्तस्पष्टच्छन्नज्ञप्ताः पुष्यमत्वरसङ्घुषाश्वनां कृशेर्लोमसो अपचितश्च रुह्वरेश्छन्दसि अपरिष्कृताश्च सोमे वरितः ग्रसितस्कभितस्तभितोत्तभितजत्तविकस्ताविशंस्तृशास्त्रतरुतृतरो त्रिवरु त्रिवरो त्रिवरो त्रिरुज्वलिति क्षरिति क्षमिति वमित्यमितीति च आर्तधातुकस्येड्वलादेः स्नुक्रमोरणात्मनेपदनिमित्ते ग्रहोलिटि दीर्घः ऋतो वा न लिङि सिचि च परस्मैपदेशो इत्सनिव
ಧನ್ಯವಾದः. ಧನ್ಯವಾದः ಮಹೋದಯ. ಮುತ್ತುಲಕ್ಷ್ಮಿ ಭಗಿನಿ. ಧನ್ಯವಾದः ಮಹೋದಯ. ಧನ್ಯವಾदाः. मुत्तुलक्ष्मी भगिनी, अद्य वक्तुं शक्यते वा? इट्सनिवा लिङ्सिचोरात्मनेपदेषु ऋतश्च संयोगादेः स्वरति सूयति घूयुदितो वा रुधादिभ्यश्च रुधादिभ्यश्च निरः कुशः इन्निष्टायां तीशसः लुभरुषरिषः सनीवन्तर्धभ्रश्च दम्भुश्रीस्मृयूर्णुभरज्ञपि सनां क्लिशत्वा निष्टयोः पुंगश्च वसति क्षुधोर् इट अंचेः पूजायां लुभो विमोहने जृवृश्च्यो त्वि उदितो वा सेसिचि कृतचृतनृतः गमेरिट् परस्मैपदेषु नवृद्भ्यश्चतुर्भ्यः तासि च क्लिपः अजस्तस्वात् थल्यनिटो नित्यम् अजस्तास्वत्थल्यनिटो नित्यम् अजस्तास्वत्थल्यनिटो नित्यम्. अस्तु भगिनि, धन्यवादाः. सम्यक्. नेक्स्ट अपराजिता महोदय, have you memorized sutras? Mahadev, I joined a little late, so I'm almost about to finish the first part as well. Yeah. Didn't get you. What do you No, want to I finish? joined a little late, so I am almost about to finish the first part. Oh, meaning you are memorizing the first pada and still you are about to finish the first pada memorization, right? Yes, yes. Okay. For now, just wait. I will first ask who have memorized, then I will complete. Anyone else who has memorized till 80? Okay. Now, those who would like to read, kindly raise your hand. Aparajita, would you like to read? Aparajita, would you like to read the second pada? Yeah. You can start. Start from 61. Okay, Mahadev. अजस्तास्वत्थल्यनिटो नित्यम् उपदेशे त्वतः ऋतो भारद्वाजस्य बभूथा ततन्थजगृम्भववर्धेति निगमे Just a minute. So this we were speaking in the last class also. After that also a few of you messaged me. So here it is Jagrubhma. It is not Jagrambha. There's a mistake on the screen. It is Jagrubhma.
Babhutha tatantha jagrbhma bhavatheti nigame. I think in the book also it has been printed as Jagribhma. So you can chant that. Can you chant this again? Babhutha bhavatheti nigame. Vi- okay. विभाषासृजिदृशोः इडत्यर्तिव्ययतीनां बस्वेकाजाद्धसां विभाषागमहनविदविषां सनिं सनिवांसं ऋद्धनोऽस्ये अञ्जे सिचि स्तु सुधून्भ्यः परस्मैपदेषु यमरमणमातां सच्च स्मिपुङ्रञ्ज्वशां सनि किरश्च पञ्चभ्यः रुदादिभ्यः सर्वधातुके Sarvadhatuke. रुदादिभ्यः सार्वधातुके ईशस्ये ईडजनोर्ध्वे च लिङ्गः सलोपोऽनन्त्यस्य अतो ये यः आतोऽन्यितः धन्यवादाः. सम्यक्. Sarita Garg Bhagini. आतो नितः आनेमुक् ईदासः अष्टन् आविभक्तौ रायो हलि युष्मदस्मदोरनादेशे द्वितीयायाञ्च प्रथमायाश्च द्विवचने भाषायां योचि शेषे लोपः मपर्यन्तस्य युवावौ द्विवचने यूयवयौजसि त्वाहौसौ तुभ्यमय्यौ नै तव ममौनसि त्वमावेकवचने प्रत्ययोत्तरपदयोश्च त्रिचतुरो स्त्रियान् तिस्रचतस्र There, just a second, अचिरारित Bhagini. Achiratah. So here, Trichaturo Striyan Tisra Chatasra. Don't stress there. Tisra Chatasra. Don't tell Tisra Chatasra. ओके ओके It is Tisra Chatasra. तिस्रचतस्र Can you chant the whole sutra again? त्रिचतुरो स्त्रियान् तिस्रचतस्र अचिरारितः जरायां जरसंयन् जराय जरसंयस् जराय Jarasanyatarasyam. जरसन्यतरस्यां धन्यवादाः. धन्यवादः सम्यक् उक्तम्. सुजाता भगिनी. सुजाता भगिनी. Sujata Bhagini, can you unmute yourself? श्रूयते वा? आं श्रूयते भगिनि. नमस्ते. जराया जरसन्यतरस्यां त्यदादीनामः किमः कः कुतिहोः क्वाति तदोस्ससावनन्त्ययोः अदस औसुलोपश्च इदमोमः दश्च यस्सौ इदोय् पुंसि अनाप्यकः हलिलोपः व्रजेर्वृद्धिः व्रजेर्वृद्धि अचोङिणिति अत उपधायाः तद्दितेष्वचामादेः किति च सिचिप्रभौ इत्सनि अचस्तावद् आतो जरायाष्टादश इति पाणिनीय सूत्रपाठे सप्तमाध्याये द्वितीयः पादः. So here
Try to join the Sandhi center. Sichip prabhavit sanyachastasvadato jaraja ashtadasha. सिचि So, प्रभौ प्रभावित प्रभावित सन्यचस्तास् प्रभावित सन्यचस्थावद् तास्वत् धातो it is जराय achastasvat अचस्थात् tasvat. तास्वत् जरायाष्टादश इति सम्यक् पाणिनीयसूत्रपाठ धन्यवादः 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 श्रीकृति नारायण how many have you memorized वयं मेमरैस् न प्रथमदश मेमरैस् पादमेव प्रथमदश प्रथम अत्र प्रथमदश मेमरैस् अत्र दशसूत्राणि अस्तु अस्तु दृष्ट्वा पठन्ति किल पठतां किल अस्तु महोदय विधिः परस्मैपदेषु अतोल्रान्तस्य वदव्रजहलन्तस्याचः नेटि ह्यन्तक्षणश्वसजागृणिष्ण्येदिताम् ऊर्णोतेर्विभाषा अतो हलादेर्लघोः नेङ्वशीकृति तितुत्र नेड् not ning नेड्वशीकृति तितुत्र तथा शिशुसरकसेषु च एका च उपदेशेऽनुदात्तात् श्युकः किति सनिग्रहगुहोश्च कृसृभृवृस्तुदृसृश्रुवो लिटिं श्वीदितो निष्ठायां यस्य विभाषा आदितश्च विभाषाभावादिकर्मणोः क्षुब्धस्वान्तध्वान्तलग्नं लिष्टविरिब्धपाण्ठभाढानि मन्थमनस्तमस्सक्ता विस्पष्टस्वरानायासभृशेषु एकं क्षणं अत्र विरुद्धभाण्टबाढानि फाण्ट महाप्राणः नास्ति बा महाप्राणः नास्ति ढानि मिलित्वा वदामश्चेत् क्षुब्धस्वान्तध्वान्तलग्नं लिष्टविरिब्धपाण्टबाढानि मन्थमनस्तम् विरिब्धपाण्ठबाढानि प्रारम्भतः वदतु क्षुब्धस्वान्तलग्नं लिष्टविरिब्धपाण्ठबाढानि मन्थमनस्तमस्सक्ता विस्पष्ट स्वरानायासभृशेषु कृषि वैयात्ये दृढस्थूलबलयोः प्रभौ परिवृढः वृडः कृच्छ्रगहनयोः कषः खुशिरविशब्दने अदो सन्निविभ्यः अभेश्चाविदूर्ये नेरध्ययने वृत्तं वादान्तशान्त पूर्णदस्तस्पष्ट छन्नज्ञप्ताः शङ्कुषा स्वनां हृषेर्लोमसु अपचितश्च हृह्वरेश्च छन्दसि अपरिङ्क्तांश्च अपरिहृताश्च समे सोमे वरितः
Is my voice audible properly? Can anyone else confirm? Just Yes, Yes, your Mahodaya. voice just is a minute. audible, Mahodaya. Your voice audible. Your voice That's is what is. audible, Mahodaya. Then Narayana, there's some issue with your internet. Can you check? Your voice is breaking. इदानीं श्रूयते वा महोदय? इदानीं श्रूयते, परन्तु मध्ये मध्ये किञ्चित् तत्र सम्यक् नास्ति भवति। इदानीं पुनः वदतु। ग्रसितस्तभित स्कभित एकं वरुतृ वरुतृ वरुत्रीरुज्ज्वलिति क्षरीति क्षमिति वमित्यमिति च आर्थधातुकस्येड्बलादे स्नुक्रमोरनात्मने पदनिमित्ते ग्रहो लिटि दीर्घः वृत्ते वा वृतो वा न लिङि सिति च परस्मैपदेषु इतोपि अभ्यासः अपेक्षितः। अस्तु, गोदा भगिनी। पाठः आरम्भं कर्तुं शक्यते वा? गोदा भगिनी कथमस्ति? सम्यक् अस्मि महोदय। कृपया सर्वे तत्र यथाशक्ति कृपया वीडियो आन् कुर्वन्तु इति प्रार्थये। नूतनपाठं पठामः। सप्तमाध्यायस्य द्वितीय। Your voice is very feeble. श्रूयते वा? Now how is it, sir? Mahodaya. Arun Kumar. श्रूयते Arun Kumar महोदय। Mahodaya. It is audible now, sir. धन्यवादाः। स्नेहा भगिनी सिद्धा अस्ति वा? महोदय सिद्धा। स्क्रीन् करणीयं खलु? अथ पाणिनीयसूत्रपाठे सप्तमाध्याये तृतीयः पादः। अथ पाणिनीयसूत्रपाठे सप्तमाध्याये तृतीयः पादः। अथ पाणिनीयसूत्रपाठे सप्तमाध्याये तृतीयः पादः। देविका शिंशपा देविका शिंशपा देविका शिंशपा दित्यवाड् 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 दीर्घसत्र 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 श्रेयसामात् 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 केकय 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 मित्रयु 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 प्रलयानां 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 यादेर्यः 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 न यवाभ्यां
नयवाभ्यां नैवाभ्यां पदान्ताभ्यां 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 नयुवाभ्यां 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 पदान्ताभ्यां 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 पूर्वौतु पूर्वौतु ताभ्याम् ऐच ताभ्याम् ऐच ताभ्यामैच उत्तमम् द्वारादीनां च द्वारादीनां च न्यग्रोधस्य न्यग्रोधस्य च केवलस्य च केवलस्य न कर्म व्यतिहारे न कर्म व्यतिहारे others also please if you can switch on the video स्वागतादीनां च स्वागतादीनां च श्वादेरी श्वादेरी री स्वादेरिनी पदान्तस्य पदान्तस्य अन्यतरस्याम् उत्तरपदस्य अवयवादृतोः सुसर्वार्धात् जनपदस्य Srividya, you are able to tell? Srividya, you are able to tell? Astu. दिशो मद्ग्राणां very good, very good. You can mute yourself. प्राचां ग्राम ग्रामनगराणां संख्यायाः संवत्सर संख्यस्य च वर्षस्य भविष्यति परिमाणान्तस्य असंज्ञाषाणयोः So this asamnya is there, no? Samnya. Asanya, we should not tell. Samnya. That is Vedic pronunciation. Parimanantasya asamnya shanayoho je proshtapadanam
जे प्रोष्ठपदानां जे प्रोष्ठपदानां हृद्भग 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 सिन्ध्वन्ते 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 पूर्वपदस्य च पूर्वपदस्य च अनुशतिकादीनां च अनुशतिकादीनां च देवताद्वन्द्वे च देवताद्वन्द्वे च नेन्द्रस्य परस्य नेन्द्रस्य परस्य दीर्घाच्च वरुणस्य दीर्घाच्च वरुणस्य प्राचान्नगरान्ते प्राचान्नगरान्ते वेरी गुड जंगलधेनु जंगलधेनु वलजान्तस्य वलजान्तस्य विभाषितमुत्तरम् अर्थात् परिमाणस्य पूर्वस्य तु वा नातः परस्य प्रवाहणस्य ढे तत्प्रत्ययस्य क्षम्यतां तत्प्रत्ययस्य च नयशुचीश्वर क्षेत्रज्ञ कुशलनिपुणानां यथा पुरयोः पर्यायेण हनस्तोचिन्नलोः आतोयुक् चिन्कृतोः नोदात्तोपदेशस्य मान्तस्य अनाचमेः जनिवध्योश्च जनिवध्योश्च अर्तिह्री व्ली री क्नूयी क्ष्मा क्ष्माय्याताम् पुग्नौ ಇದೆ पुङ्नौ केषुचित्सु पुस्तकेषु पुग्नौ इति भवति प्रायः पश्यामः शाच्छा साह्वाव्या वेपायुक् वेपायुक्
वो विधूनने जुक वो विधूनने जुक वो विधूनने जुक लीलोः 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 लुग्लुकौ नुग्लुकौ नुग्लुकौ अन्यतरस्याम् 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 स्नेहविपातने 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 भियो हेतुभये भियो हेतुभये भियो हेतुभये टुक् शुक् शुक् स्फायो वः स्फायो वः स्फायो वः शदेरगतौ तः शदेरगतौ तः शदेरगतौ तः रुहः पोऽन्यतरस्याम् रुहः पोऽन्यतरस्याम् रुहः पोऽन्यतरस्याम् प्रत्ययस्थात् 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 कात् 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 पूर्वस्य आत पूर्वस्यात् पूर्वस्यात् इदाप्यसुपः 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 न यासयोः न यासयोः न यासयोः उदीचामातस्थाने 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 यकपूर्वायाः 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 भस्त्रैषा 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 जाज्ञा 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 द्वा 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 स्वानै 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 पूर्वाणामपि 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 अभाषितपुंस्काच्च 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 आदाचार्याणाम् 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 ठस्येकः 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 इसुसुप्तान्तात्कः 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 चजोः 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 कुघिन्यतोः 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 न्यङ्क्वादीनाञ्च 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 हो हन्ते हो हन्ते हो हन्ते हो हन्तेर्निन्येषु हो हन्तेर्निन्नेषु हो हन्तेर्निन्नेषु अभ्यासाच्च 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 So the previous one, ho hantehe, haha hantehe, nit neshu. So nin that cha cha ja ja nya, that is half. So nin neshu, ta plus ta neshu will become na, double annasika sandhi. So nin neshu, ho hante निन्नेषु हो हन्तेर्निन्नेषु हो हन्तेर्निन्नेषु the double so if you see that Sneha,
Sneha, are you there? Hari Om. Hari Om Mahodaya. Ohante nininneshu. Nininneshu. That ni first cha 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 ni. Ta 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 ni. Then double na we have done. Ohante nininneshu. Ho hanternininneshu. Ho hanternininneshu. Abhyasacha. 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 Herachani. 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 Sanlitorjeh. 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 Vibhashacheh. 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 Nakwadeh. Nakwadehe. Nakwadehe. Ajivrajyoscha. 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 Bhujanyabjau. Bhujanyubjau. Bhujanyubjau. Panyupatapayoh. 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 धन्यवादः विहान अस्ति वा I'm Sarasmi. सिद्धः अस्ति वा वक्तुं I'm Sir. प्रयाजानुयात् some echo is coming. प्रयाजानुयाजौ यज्ञाङ्गे प्रयाजानुयाजौ यज्ञाङ्गे. प्रयाजानुयाजौ यज्ञाङ्गे. प्रयाज प्रयाज अनुयाजौ अनुयाजौ यज्ञाङ्गे यज्ञाङ्गे वञ्चेर्गतौ वञ्चेर्गतौ ओक उचके ओक उचके न्य आवश्यके यजयाच रुच प्रवचर्चश्च वचो शब्द संज्ञायां प्रयोज्यनियोज्यौ शक्यार्थे भोज्यं भक्ष्ये घोरलोपोलेटिवा ओतस्यनि क्षस्याचि लुग्वा दुहादिहलिह गुहाम् आत्मनेपदे दन्त्ये क्षमामष्टानां दीर्घश्यनि
दीर्घश्यनि ष्टिवुक्लमु ष्टिबुक्लमु चमांशिति चमांशिति क्रमः परस्मैपदेषु क्रमः परस्मैपदेषु ईषुगमि ईषुगमि यमांछः यमांछः The next sutra is a long sutra. Just observe where I am splitting. Okay, everybody, please observe that, because in the web version there is no split given there. So please observe where all I am splitting. Paghra पाघ्राध्मा sthamnadan स्थाम्नादान् drishyarti दृश्यर्ति sarti सर्ति shadasadam शदसदां pibajikradhama पिबजिघ्रधम tishtha mana yacha तिष्ठमनयच्छ pashya pashyarcha पश्यर्छ धौषीयसीदाः धौषीयसीदाः न्याजनोर्जा न्याजनोर्जा वादीनां ह्रस्वः वादीनां ह्रस्वः मीनातेर्निगमे मीनातेर्निगमे मिदेर्गुणः मिदेर्गुणः जुसि च जुषि च सार्वधातुक सार्वधातुक आर्धधातुकयोः आर्धधातुकयोः जाग्रोविचिन् जाग्रोविचिन् नल् नित्सु नल्नित्सु पुगन्त पुगन्त लघूपधस्य च लघूपधस्य च नाभ्यस्तस्याचि नाभ्यस्तस्याचि इति पीति सार्वधातुके सार्वधातुके भूसुवोस्ति भूसुवोस्तिनि उतो वृद्धिर्लुकि उतो वृद्धिर्लुकि हलि हलि ऊर्णोतेर्विभाषा ऊर्णोतेर्विभाषा गुणोपृक्ते गुणोपृक्ते तृणः इम् तृणः इम् ब्रुव ईट् ब्रुव ईट् यङो वा यङो वा तुरुस्तु संयमः
तुरुस्तु संयमः तुरुस्तु संयमः सार्वधातुके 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 अस्ति सिचो पृक्ते अस्ति सिचो पृक्ते अस्ति सिचो पृक्ते बहुलं छन्दसि बहुलं छन्दसि बहुलं छन्दसि रुद्रश्च पञ्चभ्यः रुदश्च पञ्चभ्यः रुदश्च पञ्च रुदश्च रुदश्च- पञ्च अहं रुद्रश्च इति उक्तवान् रुदश्च पञ्चभ्यः रुदश्च पञ्चभ्यः रुदश्च पञ्चभ्यः अड्गार्ग्यगालयोः गालवयोः अड्गार्ग्यगालवयोः अड्गार्ग्यगालवयोः अधः सर्वेषाम् अधः सर्वेषाम् अतो दीर्घो ययि अतो दीर्घो यङि सुपि च सुपि च बहुवचने झल्येत् बहुवचने झल्येत् ओसि च ओसि च आङि चापः आङि चापः सम्बुद्धौ च सम्बुद्धौ च आङि चापः अम्बार्थनद्योर्ह्रस्वः अम्बार्थ अम्बार्थ नद्योर्ह्रस्वः नद्योर्ह्रस्वः ह्रस्वस्य गुणः ह्रस्वस्य गुणः जसि च जसि च ऋतोङि सर्वनामस्थानयोः ऋतोङि सर्वनामस्थानयोः ऋतोङि ऋतोङि सर्वनामस्थानयोः घेर्निति घेर्निति आण्नद्याः आण्नद्याः याडापः याडापः सर्वनाम्नः स्यात् सर्वनाम्नः स्यात् ह्रस्वश्च ह्रस्वश्च विभाषा विभाषा द्वितीया तृतीयाभ्याम् द्वितीया तृतीयाभ्याम् ङेराम् ङेराम् नद्याम्नीभ्यः नद्याम्नीभ्यः इदुद्भ्याम् इदुद्भ्याम् औत् औत् अच्छघेः अच्छघेः आङोना स्त्रियाम् आङोनस्त्रियाम् देविका देवता स्फायो भुजमीनातेः स्फायो भुजमीनातेः
अतो दीर्घो विंशतिः अतो दीर्घो विंशतिः अतो दीर्घो विंशतिः इति पाणिनीयसूत्रपाठे इति पाणिनीयसूत्रपाठे इति पाणिनीयसूत्रपाठे सप्तमाध्यायस्य तृतीयः पादः सप्तमाध्यायस्य तृतीयः पादः सप्तमाध्यायस्य तृतीयः पादः उत्तमम्. So very nicely recited both Sneha in our friend Vihan. So this is fairly easier than the second pada with respect to number of lengthy sutras, but it has with the number of the sutras, 120 sutras we have, whereas in the previous one we had about 180, 17, 18 we have. So only 2 sutras more, but only one lengthy sutra is there. But if you understand that sutra, Pagradma Sthabna Dandrishyati Sakti that is the only lengthy sutra. So there are Pagradma Sthabna Dandrishyati Sakti Shadasadam. That is one half of the sutra. So for Pa will become people, Gra will become Jikra, Dma will become Dama. So like that is the Padesha which is being told. So till Sadam is one half of the sutra. From Pipa to the list is second half. So like that, some techniques we have to adopt to remember the split. Sometimes in ashtadhyay.com, in that website, the split is not sometimes not at all given. Especially here in the first 3, 4 sutras, I did not see any. So balance, I think, are fairly straightforward. This Pohante Ninyeshu, that is a very challenging sutra for pronunciation. That is 54, I think. So please, probably I myself might have not pronounced correctly sometimes. Sometimes I get it right, sometimes I don't get it right. But you definitely listen to the audio for the 54th sutra, at least 10 times you listen. Then you will get it right. 54th sutra. That is the most tricky pronunciation sutra. Balance, everything is very, very easy. One is a lengthy sutra, one is the 54th sutra. Because it has got 3 Anunasika letters and it is slightly challenging. So Devanatha Parthasarthi 40th sutra. 40th sutra is very straightforward. Bhiyo hetu bhaye shuk. 50th sutra, I think he wants tasyeka. So 40th and 50th sutra are very easy. So I think balance, I think, are slightly straightforward. Anyhow, we have 4 more classes to learn the sutras, pada wise, little bit extended pada, then the full sutra. 4 classes anyhow we will be learning. Sarvebhyaha Ram Ram Ram. Namaskaraha. Loka Samastaha Sukhino. I am very happy that all of you are learning. I will be sometime in the class when you are practicing. I am listening to all of you. So don't worry if Amogha is making the practice, still I am there in the class. I am listening to what you are doing. Sometimes I may take leave or I may not be there in office or somewhere. That's why he may take the class. But I am listening to all yours practice and other. Dhanyavadaha. Very great batch. We will all learn 7th and 8th Adhyaya in the same way. We will not miss a single class. We will also try to motivate each other in the WhatsApp group. If somebody has any difficulty, you can help me. Dhanyavadaha. Don't forward any other messages apart from related to Ashtadhyaya. Dhanyavad. Ram Ram Mahodaya. Ram Ram. ಧನ್ಯವಾದ. ಧನ್ಯವಾದ.